वाराणस्यां भैरवो देवो संसारभयनाशनः अनेकजन्मकृतं पापं स्मरणेन विनश्यति। वाराणस्यां पूर्वभागे व्यासो नारायण स्वयं तस्य स्मरणमात्रेण अज्ञानी ज्ञानवान् भवेत्। वाराणस्यां पश्चिमे भागे भीमाचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्याम् उत्तरे भागे समर्थुर्नाम वैदुजः तस्य स्मरणमात्रेण निर्धनो धनवान् भवेत्। वाराणस्यां दक्षिणे भागे कुकुटो नाम ब्राह्मणः तस्य स्मरणमात्रेण दुःस्वप्न सुषुप्नो भवेत्। उमा उषा च वैदेही रमा गङ्गेति पञ्चकं प्रातरेव पठन् नित्यं सौभाग्यं वर्धते सदा। सोमनाथो वैद्यनाथो धन्वन्तरिनाथो अश्विनो पञ्चैतान् स्मरेन् नित्यं व्याधि तस्य न जायते। कपिला कालयोऽनन्तो वासुकेस्तक्षकस्तथा पञ्चैतान् स्मरोन् नित्यं विषबाधा न जायते। हर हरि हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं वै स्मरेन् नित्यं घोरसङ्कटनाशनम्। आदित्यश्च उपेन्द्रश्च चक्रपाणिर्महेश्वरा दण्डपाणिप्रतापिष्याच्युतबाधा न बाधते। वसुर्वरुणसोमौ च सरस्वती च सागरा पञ्चैतान् स्मरेन् नित्यं यस्तु तृषां तस्य न बाध्यते। सनत्कुमार